श्री विठ्ठल अष्टोत्तरशतनामावली। ॐ विठ्ठलाय नमः। ॐ पुण्डरीकाक्षाय नमः। ॐ पुण्डरीकनिभेक्षणाय नमः। ॐ पुण्डरीकाश्रमपदाय नमः। ॐ पुण्डरीकजलाप्लुताय नमः। ॐ पुण्डरीकक्षेत्रवासाय नमः। ॐ पुण्डरीकवरप्रदाय नमः। ॐ शारदाधिष्ठितद्वाराय नमः। ॐ शारदेन्दुनिभाननाय नमः। ॐ नारदाधिष्ठितद्वाराय नमः। ॐ नारदेशप्रपूजिताय नमः। ॐ भुवनाधीश्वरीद्वाराय नमः। ॐ भुवनाधीश्वरीश्वराय नमः। ॐ दुर्गाशितोत्तरद्वाराय नमः। ॐ दुर्गमागमसंवृताय नमः। ॐ क्षुल्लपेशीपिनद्धोरुगोपेष्ट्याश्लिष्टजानुकाय नमः। ॐ कटिष्ठितकरद्वन्द्वाय नमः। ॐ वरदाभयमुद्रिताय नमः। ॐ त्रेतातोषणपालस्थत्रिविक्रमाय नमः। ॐ तितौक्षेत्रपाय नमः। ॐ अश्वत्थकोटीश्वरवरप्रदाय नमः। ॐ करवीरस्थाय नारीनारायणाय नमः। ॐ नीरासङ्गमसंस्थाय नमः। ॐ सैकतप्रतिमार्चिताय नमः। ॐ वेणुनादेन् देवानां मनःश्रवणमङ्गलाय नमः। ॐ देवकन्याकोटिकोटिनीराजितपदाम्बुजाय नमः। ॐ पद्मतीर्थस्थिताश्वत्थाय नमः। ॐ नराय नमः। ॐ नारायणाय महते नमः। ॐ चन्द्रभागाशरोनीरकेलिलोलदिगम्बराय नमः। ॐ ससध्रीचीत्सविशूचीरिति श्रुत्यर्थरूपधृशे नमः। ॐ ज्योतिर्मये क्षेत्रवासिने नमः। ॐ सर्वोत्कृष्टत्रयात्मकाय नमः। ॐ स्वकुण्डलप्रतिष्ठात्रे नमः। ॐ पञ्चायुधजलप्रियाय नमः। ॐ क्षेत्रपालाग्रपूजार्थिने नमः। ॐ पार्वतीपूजिताय नमः। ॐ चतुर्मुखास्तुताय नमः। ॐ जगन्मोहनरूपधृशे नमः। ॐ विष्णवे नमः। ॐ मन्त्राक्षरावलीहृस्तकौस्तुभ ओरस्थलप्रियाय नमः। ॐ स्वमन्त्रोज्जीवितजनाय नमः। ॐ सर्वकीर्तनवल्लभाय नमः। ॐ वासुदेवाय नमः। ॐ दयासिन्धवे नमः। ॐ गोगोपीपरिवारिताय नमः। ॐ युधिष्ठिरहतराततये नमः। ॐ मुक्तकेशिने नमः। ॐ वरप्रदाय नमः। ॐ बलदेवोपदेष्ट्रे नमः। ॐ रुक्मिणीपुत्रनायकाय नमः। ॐ गुरुपुत्रप्रदाय नमः। ॐ नित्यमहिम्ने नमः। ॐ भक्तवत्सलाय नमः। ॐ भक्तारिघ्ने नमः। ॐ महादेवाय नमः। ॐ भक्ताभिलषितप्रदाय नमः। ॐ सव्यसाचिने नमः। ॐ ब्रह्मविद्यागुरवे नमः। ॐ मोहापहारकाय नमः। ॐ भीमामार्गप्रदात्रे नमः। ॐ भीमसेनमतानुगाय नमः। ॐ गन्धर्वानुग्रहकराय नमः। ॐ अपराधसहाय हरये नमः। ॐ स्वप्नदर्शिने नमः। ॐ स्वप्नदृश्याय नमः। ॐ भक्तदुःस्वप्नशान्तिकृते नमः। ॐ आपात्कालानुप्रेक्षिणे नमः। ॐ अनपेक्षाय नमः। ॐ जनैरपेक्षिताय नमः। ॐ सत्योपयाचनाय नमः। ॐ सत्यसन्धाय नमः। ॐ सत्याभितारकाय नमः। ॐ सत्याजानये नमः। ॐ रमाजानये नमः। ॐ राधाजानये नमः। ॐ रथाङ्गबाजे नमः। ॐ शिञ्चनाय नमः। ॐ गोपैः क्रीडनाय नमः। ॐ दधिदुग्धापहारकाय नमः। ॐ बोधन्युत्सवयुक्तीर्थाय नमः। ॐ शयनयुत्सवभूमिभागे नमः। ॐ मार्गशीर्षोत्सवाक्रान्तवेणुनादपदाङ्कभूवे नमः। ॐ दधियन्नव्यञ्जनाभोक्त्रे नमः। ॐ दधिभूजे नमः। ॐ कामपूरकाय नमः। ॐ बिलान्तर्धानसत्केलिलोलुपाय नमः। ॐ गोपवल्लभाय नमः। ॐ सखिनेत्रे पिधायाशु कोऽहं पृच्छाविशारदाय नमः। ॐ समासमप्रश्नपूर्वमुष्टिमुष्टिप्रदर्शकाय नमः। ॐ कुटिलीलासु कुशलाय नमः। ॐ कुटिलालकमण्डिताय नमः। ॐ सारीलीलानुसारिणे नमः। ॐ सदावाहक्रीडापराय नमः। ॐ कार्नाटकीरतिरताय नमः। ॐ मङ्गलोपवनस्थिताय नमः। ॐ माद्याह्नतीर्थपूरेक्षाविस्मायितजगत्त्रयाय नमः। ॐ निवारितक्षेत्रविघ्नाय नमः। ॐ दुष्टदुर्बुद्धिभञ्जनाय नमः। ॐ बालुकवृक्षपाषाणपशुपक्षिप्रतिष्ठिताय नमः। ॐ आशुतोषाय नमः। ॐ पाण्डुरङ्गाय नमः। ॐ सुपावनाय नमः। ॐ पुण्यकीर्तये नमः। ॐ परस्मै ब्रह्मणे नमः। ॐ ब्रह्मण्याय नमः। ॐ कृष्णाय नमः। इति श्रीपद्मपुराणान्तर्गता श्रीविठ्ठलस्तोत्रशतनामावली समाप्ता। हरे कृष्णा कृष्ण कृष्ण हरे हरे, हरे राम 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 हरे हरे।